विचेष्टित इति एतत् परं स्तोत्रं जनमङ्गलसङ्गीतम् यः पठेत्तेन पठितं भवेद् वै सर्वमङ्गलम् यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेच्च वा एतत् तस्य तु पापानि नश्येयुः किल सर्वश एतत् संशयमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किमपि हरिकृष्ण प्रसादतः भूतप्रेतपिशाचानां डाकिनीं ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रव अभिचारो रिपुकृतो रोगः चान्योपद्रवः अयुतावर्तनादस्य नश्यति एव न संशयः दशावृत्त्या प्रतिदिनमस्याभीष्टं सुखं भवेत् गृहेभिः पठनीयम् इदं ततः ॐ घनश्यामाय विद्महे हरिकृष्णाय धीमहि तन्नो हरि प्रचोदयात् ॐ गणानान्तवा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदयानः शृण्वन्नोतिभिः सिद्धसाधनमं निसुषित गणपते गणेशोद्वामाहुरिव्रतमं कविना नरुतेत्वतेति क्रियते किञ्चनारे महामर्कं भगवं चित्रमर्च सांगाय स्वपरिवाराय नमो अवतारिणे स्वामिनारायणाय नमो गणपतये सिद्धिविनायकाय नमः ओम नमोस्तुते महावीर महाबल पराक्रम वैरिभीषण रूपाय रावणोत्रासनायिने नमो हरावताराय शीलावृक्षायुधाय च रक्षसैन्य विमर्दाय नमस्तुभ्यं नमस्य शशविने नमो हनुमते तुभ्यं लङ्कानगरदाहिने दशग्रीवसुतगणाय सीताशोकविनाशिने नमोस्तुते महायोगिन् सदा सुन्दान्तरात्मने सीतारामातिहृदयाय नमस्ते चिरञ्जीविने नमः कपीन्द्रते नित्यं सर्वरोगविनाशिने।